आप तो लाइव हो गए। लाइव हैं? आप लाइव हो गए उधर से। तो लाइव है, देखो तो। हाँ, आप लाइव चल रहे हैं। तो फिर वहाँ मैं जाऊँ, शुरू करूँ, लेकिन वहाँ से कुछ पता नहीं लग रहा। उधर नेटवर्क नहीं चलता ना सिम। यहाँ भी नेटवर्क खराब है। यहाँ चलता है, अंदर साइड कोई बात धीमा नहीं, हो जाता है। तो अभी ठीक है। इधर कोई साइड में भैया ये ठीक है क्या? आवाज़ बंद हो जाती साइलेंट मोड में है क्या? सभी कुछ चल रहा है, साइलेंट हो जाएगा वैसे में। अब ये ठीक है क्या? देखो तो। है। हाँ, ग्रुप चल रहा है। आवाज भी जा रही है? पूछ, आवाज जा रही है क्या? आवाज़ आ रही नहीं, सुनाई नहीं सुनाई। नहीं, उधर से आवाज आनी चाहिए। आना चाहिए। हाँ, शुरू कीजिए। कैसे बोल रहे हैं? ठीक है बेटा, मैं देखता हूँ। अब ठीक करवा करके लाया हूँ दूसरे से। भैया भगवान करे ऐसी विपत्ति इस जन्म में फिर कभी न दे। ये तो खूब बढ़िया शास्त्र का हो गया मामला। ये सही में हे भगवान, दारुण कष्ट है ये मेरे जीवन का, ये चरम अब काल हो। हे भगवान, ऐसा नरक है सब आधुनिक यंत्र से। मेरी आवाज जा रही है? आवाज आ रही है गुरुजी, अब इसका मतलब ठीक हो गया। हाँ भैया, अब आरंभ करता हूँ। तवास्मि जानकी कांत कायेन मनसा गिरा, रामकांते तवैवास्मि युवामेव गति मम। प्रतीक्षचरणाः शास्त्रचिन्तनैकजीवनाः शब्दविद्याचनाः सज्जनाः गुरुजनाः अन्तेवासिनश्च महदिदं सौभाग्यस्थानं मामकं यत् भगवत्सायुज्यं प्राप्तानां पुण्यश्लोकानां अप्रतिम पांडित्य विभूषितानां आचार्य श्री राम मनोहर मिश्र गुरुचरणानां पावन स्मृतौ तदीय शिष्येषु अन्यतमेन पंडित प्रकांडेन एतत् व्याख्यानमाला मालायाः अध्यक्षेण आचार्य रमाकांत पांडेय महाशयेन प्रकल्पितायां शेखरभूतिम् उपजीव्य गुरुगुणानुसंधान समुज्ज्वलायां व्याख्यानमालायां मयापि वाक्सपर्याम् अनुष्ठातुं कश्चित् अवसरः समासादितः। को न जानाति विद्वत् समवाये गुरुवर्य मिश्र महोदयानां विलक्षणां कांचित् शैलीं गहन ग्रंथाध्यापन प्रसंगे अंतेवासी जन मनः संतर्पण प्रावीण्यम् अतश्च तदनुकंपया विलसति काचित् महती परंपरा शिष्याणां शास्त्रं समुज्जीवयन्ति तेषां। मयापि एकवारम् उभय प्राप्तो कर्मणि इति सूत्रम् उपजीव्य तत्र नियम्य भावं साधयतां तेषाम् अप्रतिमं पांडित्यम् अन्वभावि आचार्य श्री राम सलाही द्विवेदिनाम् अनुग्रहेण एकवारं तदीय चरमं दर्शनं मया व्यधायि सौभाग्यात् दिल्ल्यां तदीयोपचार प्रसंगे व्याकरणे तलावगाहि पांडित्यं बिभ्राणैः आचार्य रमाकांत पांडेय महाशयैः प्रयुक्तोऽहं सम्प्रति गुरुजनानुग्रहेण यावद्बुद्धिबलोदयं यथासमयम् अपवादपदार्थं विवरितुं
किंचिदुत्सहे तथापि यतिमात्रं बिभेमि युक्तायुक्त परीक्षण निगशायमानानां वाराणसेयानां दुर्दांत पंडितानां समक्षं किमपि आलपितुम्। अतः अत्र तदीयम् अभयदानमेव मम जीवननिदानं संपत्स्यते। विदन्तेव भवन्तः पुण्यतममिदं शास्त्रं व्याकरणशास्त्रं। तस्मिन् व्याकरणशास्त्रे परिभाषाणां विविधशास्त्रोपकारकेषु महनीयं स्थानं विद्यते। तत्र अतिगहनं तदीयं रहस्यम् अधिगन्तुं शेखरे भूतिसदृश्यां टीकायां प्रतिपङ्क्ति परिश्राम्यन्ति विद्वांसः। तत्र प्रकृतिप्रत्ययादेः परमार्थतः काल्पनिकत्वेपि प्रक्रियाविज्ञानस्य अनिवार्यता विद्यते। तद्दिशि पदसाधुत्व विवेचनावसरे व्युत्पादनावसरे भवन्ति विविधाः विप्रतिपत्तयः विदुषामपि तत्र व्यवस्थापयितुम् एकां परिभाषाम् अवतारयति। सा च परिभाषा पूर्वपरनित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः इति। तत्र एतेषु पूर्वं सूत्रं बाध्यं भवति, उत्तरं च सूत्रं तद्बाधकं भवति इति परिभाषायाः आन्तरः अभिप्रायः। सर्वान्ते इदम् आयातं यत् अन्तरङ्गादपि अपवादो बलवान् भवति। येन दैत्यारिः श्रीशः इत्यादि स्थले परमपि सवर्णदीर्घं बाधित्वा अन्तरङ्गत्वात् आद्गुणे यणि च प्राप्ते अपवादत्वात् सवर्णदीर्घः एव जायते। तत्रैव मूले उक्तं तत्र अपवाद पदार्थम् आह येन न प्राप्ते यो विधिरारभ्यते स तस्य बाधको भवति इति। यद्यप्यत्र रूढं परिभाषास्वरूपं तल्लक्षणात्मकम् अत्र उपवर्णितं, तथापि व्युत्पत्तिलभ्योऽपि कश्चिदर्थः तदनुकूलः एव। तद्यथा अपवदनम् अपवादः अप इति वर्जनार्थस्य द्योतकं पदम् उक्तं च सूत्रकारेण स्वयमेव अपपरिवर्जने इति सूत्रे वर्जयित्वा ज्ञापनं वर्जयित्वा प्रवर्तनम् अपवादः इत्यस्य इदं तात्पर्यं यो सोद्देश्यात् नाम विशेषशास्त्रोद्देश्यात् अतिरिक्तं यत् सामान्यशास्त्रोद्देश्यं तद्वर्जयित्वा तत् उद्दिश्य विध्यन्तरेण साक्षात् परम्परया वा यल्लक्ष्यं संस्करोति तादृशं शास्त्रम् अपवादशास्त्रं भवति। तद्यथा शास्त्रान्तर्यमेकम् उदाहरणम् उपन्यस्यते। तद्यथा अग्निशोमीयं पशुमालभेत स्वरकामः इति यत् अपवादशास्त्रम् अपवाददेशं परिविहाय माहिंस्यात् सर्वभूतानि इति उत्सर्गशास्त्रस्य प्रवृत्तिः तत्र दृश्यते। अयम् अपवादशब्दः कोशे निन्दार्थकोऽपि विद्यते। अत्र च उद्देश्यतायां यत् संकोचीकरणं विद्यते तत् संकोचीकरणमेव अत्र गरः निन्दा। यथा संकुचिता नदीधारा वेगवती भवति तथैव अयमपि अपवादः उत्सर्गं प्रबाध्य प्रवर्तते। युक्तमाह कालिदासः अस्याः दुर्निवारं किमपि अकुण्ठम् ऐश्वर्यम् अभिव्यञ्जयन् अपवादैव उत्सर्गं व्यावर्तयितुमीश्वरः इति। अस्तु अलं शास्त्रान्तरचर्यया चिन्तया अपवादस्य बलवत्वे बीजं भवति येन न प्राप्ति न्यायः। न्यायस्य संपूर्णं स्वरूपम् अविकलं विद्वद्भिः सम्यक् ज्ञायते। येन न प्राप्ति यो विधिरारभ्यते स विधिः स तस्य बाधको भवति। अत्र वस्तुतः भूतिकारेण एकं वाक्यम् उदीरितं यत् येन न प्राप्ते यो विधिरारभ्यते स इत्येतावानेव अपवाद स्वरूपनिवेदकः अंशः। अतः परं शास्त्रप्रवृत्त्यनुकूलं लोकसिद्धं यद् वस्तु तदेव उपन्यस्यते।
अस्य अयमभिप्रायः परिभाषायां प्राप्तशब्दः भावेक्तान्तः तेन प्राप्त इत्यस्य अर्थः प्राप्तिः इति भवति। अस्य प्राप्तशब्दस्य नै समासे न लोपे अप्राप्त इति रूपे जाते तस्य निषेधार्थस्य न शब्देन क्रियते सुप्सुपेति समासः। वस्तुतः अत्रापि भूतिकारेण एकं पक्षान्तरम् उद्भावितं। पक्षान्तरः प्रशोदरादित्वात् अस्य साधुत्वं कल्पितं। यद्यपि प्रशोदरादित्व साधुत्वकल्पनं टीकान्तरे प्रत्याख्यातम्। पुनः नोलोपाभावात् निष्पद्यते नाप्राप्त शब्दः। नाप्राप्त इत्यस्य अर्थः भवति अवश्य प्राप्ति। अत्रापि विचारः अवश्यम् इति मान्तम् अव्ययं तस्य मकारलोपः कथम्? यतोहि लुम्पेदवश्यमः कृते तुङ्काम मनसोरपि इति अनुशासनात् अत्र तादृशनिमित्ततायाः अभावात् कथं मकारलोपः? तत्र इदमेव समाहितं तत्र यत् टीकायां यत्र अत्र अवश्यम् इत्यस्य अर्थे एव अवश्य इति पदं विद्यते। यथा वशं गतः इति सूत्रेण यत् प्रत्ययान्तेन तद्धितान्तं रूपं निष्पद्यते वश्यः, ततः पुनः नै समासे अवश्य इति रूपं निष्पद्यते। तत्र स्वयं भूतिकारेण उदाहरणद्वारा सूत्रकारन्यासद्वारा तस्य रूपस्य सिद्धिः उक्ता। आवश्यकाधमर्णयोः किञ्च ओरावश्यके इत्यत्र ओरावश्यक इति पदं सूत्रकारेण स्वयं विन्यस्तम्। अतो हेतोः अवश्यम् इति मान्तस्य अव्ययस्य अर्थे एव अवश्य इति पदमपि प्रयुज्यते। तस्य अत्र प्रयोगः। किञ्च इत्येतावता परिभाषायाः अयमर्थः निश्चीयते यत् यत्कर्तृकावश्य प्राप्तौ सत्यां यो विधिरारभ्यते स आरभ्यमानः विधिः अवश्यप्राप्तस्य विधेः बाधको भवति। उदाहरणार्थम् एकं सूत्रं नेतुं शक्यते। तच्च सूत्रं होढा इदानीं दृश्यतां। होढा इति सूत्रस्य पदान्ते झलि परे च हस्य धत्तुविधायकस्य दादेर्धातुर्घा इति सूत्रेण बाधो भवति। धात्वव्यवहकारत्वावच्छिन्ने धत्तुविधायकं होढा इति सूत्रं। दादी धात्वव्यवहकारे एव प्रवृत्तिमता दादेर्धातुर्घा इति सूत्रेण तस्य होढा इत्यस्य बाधः क्रियते। यत्र दादेर्धातुर्घा इति सूत्रस्य प्राप्तिः वर्तते तत्र सर्वत्र होढा इत्यस्य प्राप्तिः अस्त्येव। अतो हेतोः होढा इत्यस्य आवश्यक प्राप्तिसत्त्वे आरभ्यमानो विधिः दादेर्धातुर्घा इति विधिः अनेन विधिना अवश्य प्राप्तस्य विधेः क्रियते बाधा। एवं यदि सर्वत्र अवश्य प्राप्तस्य विधेरेव प्रवृत्तिः स्यात् तर्हि लिट् लिड् इत्यादौ धुक् धुक् इत्यादौ इव होढा इति सूत्रस्य प्रवृत्त्या दादेर्धातुर्घा इत्यस्य निर्वकाशत्वमेव स्यात्। अत इदं निर्वकाशत्वमेव बलवत्वे बीजम् अपवादशास्त्रस्य। वस्तुतः एतेन इदम् आयातं यत् विशेषशास्त्रोद्देश्य विशेषधर्मावच्छिन्न वृत्ति यत् सामान्यधर्मावच्छिन्नोद्देश्य ताकं शास्त्रं तस्य विशेषधर्मावच्छिन्नोद्देश्यताकशास्त्रेण बाधनं भवति। अत्र सामान्यधर्मेण व्यापकधर्मः तथा च विशेषधर्मेण व्याप्यधर्मः विवक्षितो वर्तते। अत्र विशेषशास्त्रोद्देश्यं विशेषधर्मावच्छिन्नं च दादिधात्वव्यवहकारत्वं तत्र च विद्यते सामान्यो धर्मः। हकारत्वं धात्वव्यवहकारत्वं वा इदं हि विशेषशास्त्रोद्देश्यं विशेषधर्मावच्छिन्न वृत्तिधर्मः व्यापकतावच्छेदकं भवति। अतो हेतोः व्यापकतावच्छिन्न उद्देश्यताकशास्त्रस्य व्याप्यतावच्छेदक उद्देश्यकशास्त्रेण क्रियते बाधनं। तेन कामं दोग्धि इत्यस्य स्थाने कामधुक् इति प्रयोगः क्रियते। कामधुक् सदृशाः प्रयोगाः तत्र दृश्यन्ते। अत्र इदानीम् एकं महत्त्वपूर्णं तथ्यं समक्षमानीयते। तच्च अस्य मूलं सूत्रं भूत्यां विलोक्यते। न हि निर्विशेषं सामान्यं क्वचित् भवति इति नियमात् सामान्यधर्मावच्छिन्नस्य विशेषधर्मावच्छिन्नवृत्तित्वं सूत्रामेव सिद्धम्।
अतो हेतोः श्रीमता नागेश भट्टेन परिभाषेन्दुशेखरे कथम व्यलेखी विशेष शास्त्रोद्देश्य विशेष धर्मावच्छिन्न वृत्ति विशेष धर्मावच्छिन्न वृत्ति यत् सामान्य धर्मावच्छिन्न उद्देश्यता का शास्त्रस्य विशेष शास्त्रेण बाधा इति श्रीमता नागेश भट्टेन कथम व्यलेखी इति प्रश्ने उच्यते। उद्देश्यतावच्छेदकावच्छेदक संबंध एव व्यापकतावच्छेदकः ग्राह्यः इति यः भ्रमः विद्यते तादृशस्य भ्रमस्य निराकरणाय तथा तादृशेन पंडितप्रकाण्डेन लिखितम्। दृश्यते च परितः उद्देश्यतावच्छेदकतावच्छेदक संबंधः एव भवति व्याप्यतावच्छेदकं किंच व्यापकतावच्छेदकं तत् यथा दादेर्धातोर्घः इति सूत्रस्य उद्देश्यतावच्छेदकं किं दादिधात्ववयव हकारत्वं दादिधात्ववयव हकारे सामान्य समवाय संबंधेन तिष्ठति किंच तस्मादत्र समवायः स्वरूप संबंधेन वा समवाय संबंधेन वा उद्देश्यतावच्छेदकावच्छेदक संबंधो भवति। अस्मिन्नेव दादिधात्ववयव हकारे धात्ववयव हकारे हकारत्वं स्वरूपतः विद्यते समवायेन वा विद्यते। अनेन प्रकारेण सिद्धं भवति यत् यः सम्बन्धः उद्देश्यतावच्छेदकावच्छेदकः स एव व्यापकतावच्छेदकः व्याप्यतावच्छेदकश्च तादृश स्थले एव वाद्यवादक भावस्य व्यवहारो भवति इति यः भ्रमः जीवति तादृशं भ्रमम् उन्मूलयितुं तादृशेन पंडितप्रकारेण नागेशभट्टेन लिखितं विशेषधर्मावच्छिन्न वृत्ति विशेषशास्त्रोद्देश्यम् इति यद् विशेषणद्वयं तत्र उपात्तं सामान्यधर्मावच्छिन्नोद्देश्यताकशास्त्रस्य तत्प्रयोजनमेव तद् उद्देश्यदानं विशेषणदानं तत्र विद्यते। सामान्यधर्मावच्छिन्नोद्देश्यताकशास्त्रस्य विशेषधर्मावच्छिन्नोद्देश्यताकशास्त्रवृत्तित्वं येन केनापि संबंधेन अभिप्रेतं विद्यते न तु उद्देश्यतावच्छेदकावच्छेदक संबंधेनैव तद्ग्राह्यम् इति तेन बोध्यते। इत्येतावता किमायातं किं वा अस्य फलम् एवं विधस्य सिद्धान्तस्य तत्र उच्यते। अतएव ऊर्ध्वनाव इत्यत्र अजादेर्द्वितीयस्य इति सूत्रेण एकाचो द्वे प्रथमस्य इति सूत्रस्य शास्त्रस्य बाधो भवति। अत्र अजादेर्द्वितीयस्य इति सूत्रस्य उद्देश्यतावच्छेदकं विद्यते अजादि धात्ववयव द्वितीयेकाच्त्वम् ऊर्ध्वधातोः नकारोत्तरवर्तिनि उकारे वर्तते स्वरूप संबंधेन तत् अस्मिन् उकारे उद्देश्यतावच्छेदक स्वरूप संबंधेन प्रथमे कास्त्वं नास्ति तच्च प्रथमे कास्त्वं स्वरूप संबंधेन प्रथमे काचि उकारे वर्तते। अतो हेतोः अत्र उद्देश्यतावच्छेदकावच्छेदकः संबंधः व्यापकतावच्छेदकश्च नैव भवति। अत्र अतो हेतोः अत्र द्वितीये काचः द्वित्वेन प्रथमे काच द्वित्वस्य बाधा कथं स्यात्। इष्यते च बाधा इष्यते च अत्र व्यापी व्यापक भावः। अतो हेतोः येन केनापि संबंधेन व्याप्यता व्यापकता च अत्र ग्राह्या इति बोधयितुं श्रीमता नागेशभट्टेन श्री शेखरे तथा लिखितम्। विशेषशास्त्रोद्देश्य विशेषधर्मावच्छिन्न वृत्ति सामान्य शास्त्रोद्देश्यं येन केनापि संबंधेन स्यात् तेनात्र उद्देश्यतावच्छेदकावच्छेदक स्वरूप संबंधेन प्रथमे कास्त्वं यद् विद्यते यद्यपि द्वितीये काचि नास्ति तथापि स्वाश्रयोत्तरत्व संबंधेन प्रथमे कास्त्वं द्वितीये काचि विद्यते एव यत्र यत्र द्वितीये कास्त्वं तत्र तत्र सर्वत्र स्वाश्रयोत्तरत्व संबंधेन प्रथमे कास्त्वं वर्तते एव। अतो हेतुः प्रथमे कास्त्वं व्यापकतावच्छेदकं द्वितीये कास्त्वं च व्याप्यतावच्छेदकं भवति। अतः द्वितीये काचो द्वित्वेन प्रथमे काचो द्वित्वस्य बाधो भवति तेन ऊर्ध्वनावः इति प्रयोगः सिद्ध्यति। इदमत्र विचार्यते हरि अनुभवः इत्यत्र संधौ इकारस्य यकारे यणि कृते हरय अनुभवः इति स्थिते अनचिच इति सूत्रेण रेफस्य द्वित्वं कथं न भवति। अस्यां शङ्कायां भाष्यकारः अनुगृह्णाति
यत् नेमौ रहौ कार्यिणौ किन्तर्हि निमित्तं भवति दुर्वचनस्य। अर्थात रेफकारयोः द्वित्वं न भवति, रेफकारयोः द्वित्वं न भवति। अत्र अचोराभ्यां द्वे इत्युक्त्वा, अचोराभ्यां द्वे इति उक्त्या रेफकारयोः द्वित्वस्य निमित्तत्वेन उपादानं विद्यते, अतः तयोर्निमित्तता वर्तते। तथा यरोद्वित्व विधानेन यरि द्वित्वस्य कार्यतापि विद्यते। यद्यपि नास्ति हकारः यर प्रत्याहारान्तर्गतः इति न भवेत् तत्र द्वित्व कार्यता, तथापि रेफस्य यर् प्रत्याहारान्तर्गतत्वेन कार्यता द्वित्वस्य तु वर्तते एव। एवञ्च एकस्मिन् रेफे द्वित्वस्य निमित्तता द्वित्वस्य कार्यता इति उभयं तिष्ठति। तस्य निमित्तता तु रेफमात्र पर्याप्ता विद्यते, कार्यता तु यर्त्वावच्छिन्ने निखिले यरि पर्याप्ता विद्यते। एवञ्च रेफे अवश्य प्राप्तायां कार्यतायां तत्र निमित्तता आरभ्यते। यदि अत्रापि कार्यता एव स्यात् तदा निमित्तता कुत्र सावकाशा भवेत्। एवञ्च अनवकाशया निमित्ताख्ये विषयतया अवश्य प्राप्ता कार्यता अत्र बाधिता भवति, बाध्यते। तस्मात् रेफः द्वित्वस्य कार्ये न भवति। एतेन शक्यते अस्माभिः वक्तुं यत् अयं बाध्यवादक भावः न केवलं सूत्रयोर्मध्ये भवति, अपि तु विषयतायामपि, विषयतानामपि भवति बाध्यवादक भावः। इदानीं किञ्चित् विचार्यते अपवादस्य यद् बाधकत्वं विद्यते तत्र किं बीजम् इत्याकाङ्क्षायां स्वयं श्रीमान् नागेशभट्टः अनुगृह्णाति, लिखति। ततः प्राप्तियोगे योग्ये अचारितार्थ्यं हि एतस्य बाधकत्वे बीजं भवति। अस्य तात्पर्यमिदं बाध्यशास्त्रस्य अप्राप्तिस्थल योग्यस्थले बाध्यशास्त्रस्य यत् अप्राप्तियोग्यस्थलं भवति तस्मिन् बाधकशास्त्रस्य अचरितार्थता एव विशेषधर्मावच्छिन्नोद्देश्यताकशास्त्रस्य बाधकत्वे बीजं भवति। नास्ति तादृशं किमपि स्थलं यत्र बाध्यशास्त्रस्य प्राप्तिर्न स्यात्, तथा बाधकशास्त्रं च तत्र चरितार्थं स्यात्। प्रत्युत दृश्यते च इदमेव यत्र बाधकशास्त्रस्य प्राप्तिर्न भवति तत्रापि बाध्यशास्त्रं चरितार्थं भवति। यथा अतः मधुलिट्, मधुलेढीति मधुलिट् इत्यादि प्रयोगेषु दादेर्धातुर्घा इति सूत्रस्य अप्राप्तिस्थलेपि यदि होढा इति सूत्रस्य सार्थक्यं दृश्यते, यदि धुक् धुक् इत्यादौ अपि ढत्वमेव स्यात् तदा घत्वं सर्वथैव व्यर्थं भवेत्। अतः व्यर्थं स ढत्वस्य तद्बाधकं भवति, घत्वं ढत्वस्य बाधकं संपद्यते। अतः परम् अपवादस्य बाधकत्वे यत् अनवकाशत्वरूपं बीजम् उपवर्णितं तद्बीजं चतुर्विधं भवति। तद्यथा तदप्राप्तियोग्ये अचारितार्थ्यं प्रथमं बीजं, तदप्राप्तियोग्ये अचारितार्थे सति कृते चारितार्थ्यं द्वितीयं, तृतीयं च पुनः तदप्राप्तियोग्ये अचारितार्थे सति कृते अचारितार्थ्यं। किंच चतुर्थं किं भवति बीजं तदप्राप्तियोग्ये अचारितार्थे सति अपवादशास्त्र प्रवृत्त्युत्तरम् उत्सर्गशास्त्र प्रवृत्तौ अपवादशास्त्र प्रणयन वैयर्थ्य संभावना इति चतुर्थं बीजम्। एतेषु बाधबीजेषु मध्ये यत् प्रथमं बाधबीजं विद्यते तेन यत्र बाधनं भवति तत्र अपवादशास्त्रम् उत्सर्गशास्त्रोद्देश्यतावच्छेदकावच्छिन्ने स्वप्रवृत्तियोग्यातिरिक्तत्वेन संकोचं करोति। तद्यथा हे रमे, हे सीते इत्यादिषु इत्यादि प्रयोग साधनावसरे किं भवति, हरिसु इत्यवस्थायां हलङ्ग्याभ्यः इति सूत्रेण सुलूपः, किंच संबुद्धौ च इति सूत्रेण आपः स्थाने एकारश्च
इति द्वयमपि सहैव प्राप्तं दृश्यते प्राप्तं भवति तत्र संबुद्धौ च इति सूत्रं हलङ्ग्याभ्यो इति सूत्रस्य अप्राप्ति स्थले कुत्रापि चरितार्थं नास्ति अतो हेतुः प्रथमबाधबीजेन स्वप्रवृत्ति योग्य संबुद्ध्य व्यवहित पूर्वत्व विशिष्ट आवन्तांगातिरिक्तत्वेन हलङ्ग्याभ्यायति शास्त्रीये उद्देश्यतावच्छेदके संकोचं करोति तेन आवन्तांगाभ्यभिहितोत्तरत्व विशिष्ट संबुद्धि सुप्रत्यय स्थले न भवति हलङ्ग्याभ्याय इति सूत्रस्य प्रवृत्ति इति फलम् अनन्तरं द्वितीय बाधबीजस्य उदाहरणम् अस्माकं पुरस्तादायाति सर्वेषाम् इति प्रयोगः सर्व आम इति स्थिते सुट्नुटोः उभयोरपि प्राप्तिरस्ति अनयोर्मध्ये सुट् तादृशः आगमः विद्यते यः नुटः अप्राप्तिस्थले कुत्रापि सावकाशो नास्ति यदि कथंचित् पूर्वं नुट् विधानं क्रियते तदापि यदागम परिभाषया नाम नुट् विशिष्टानुपूर्वी एव आम इति मत्वा तत्र सुट् शक्यते कर्तुम् अतो हेतोः तदप्राप्तियोग्ये अचरितार्थः कृते चरितार्थः सुट् द्वितीय बाधबीजेन नुटं बाधते एवं किमायातम् एतदनुसारं बाध्यशास्त्रोद्देश्यतावच्छेदकावच्छिन्ने अपवादशास्त्रे प्रवृत्तियोग्यातिरिक्तत्वेन तथा च स्वविधेय घटितातिरिक्तत्वेन च उभयथा संकोचः क्रियते एतादृश संकोचस्य इदं फलम् अयं परिणामः यत् अपवादशास्त्रस्य प्रवृत्तियोग्ये लक्ष्ये उत्सर्गशास्त्रं पूर्वमेव न प्रवर्तते अतः जादेपि अपवादशास्त्रीय विधेये तत्र उत्सर्गशास्त्रं पश्चादपि न प्रवर्तते इदा अत्र च पुनः अदन्त सर्वनामाभ्यभिहितोत्तरत्व विशिष्टस्य आमः अतिरिक्तस्थले एव नुट् स्यात् इति संकोचः क्रियते तेन संकोचेन सर्व आम इत्यस्थिते इति स्थिते यत्र पूर्वं नुट् न भवति तत्र जाते सुटि सकार विशिष्टस्य आमत बुद्ध्या पश्चात् प्राप्तोपि नुट् न भवति यतो हि सुट् घटितातिरिक्तत्वेन संकोचकरणात् तत्र नुटः प्रवृत्तिरेव न भवति वस्तुतः एतादृशः यः बाध्यबाधकभावः सबाध्यबाधकभावः तत्र कौण्डिन्यन्यायेन बाधः इत्युच्यते सर्वेभ्यो ब्राह्मणेभ्यो दधिदीयतां तक्रं कौण्डिन्याय इत्युक्ते सति ब्राह्मणत्वेन कौण्डिन्यस्य दधिदानं पूर्वं प्राप्तं भवति कौण्डिन्यत्वेन च तत्र तक्रदानमपि प्राप्तं भवति शक्यते च उभयमपि कर्तुं दधि दत्वा पश्चात् तक्रदानमपि तत्र कर्तुं शक्यते परन्तु तदप्राप्तियोग्ये अचरितार्थः यः तक्रदानविधि यद्यपि दधिदानोत्तरं चरितार्थः तथापि अनेन द्वितीय बाधबीजेन तादृशं भवति बाधनं दधिदानस्य यद्वशात् तक्रदानात् पूर्वं पश्चाद् वा न दीयते दधि कौण्डिन्याय इदानीं तृतीयबाधविचारः क्रियते यत्र तृतीयबाधबीजेन बाध्यबाधकभावः भवति तत्र उत्सर्गशास्त्रोद्देश्यतावच्छेदकावच्छिन्ने स्वीय उद्देश्यतावच्छेदकावच्छिन्नं यत् स्वप्रवृत्तियोग्यं स्थलं तदतिरिक्तत्वेन क्रियते संकोचः तद्यथा रमायामिति प्रयोगसाधनावसरे रमा नी इत्यवस्थायां ङेरां नद्यां नीभ्यः इति सूत्रं याडापः इति सूत्रस्य अप्राप्तिस्थले अचरितार्थं तथा कृते याति आवन्तात् अंगात् निर्दिश्यमानं ङेः अभावात् प्रवर्तितुं न शक्ष्यति अतो हेतोः बाध्यशास्त्रीये याडापः इति शास्त्रीये उद्देश्ये आवन्तात् अंगात् अव्यवहितोत्तरत्व विशिष्ट नित्वातिरिक्तत्वेन संकोचः विधीयते संकोचं विधत्ते येन जाते पूर्वं ङेरामि ङेः स्थाने आमि इति विधाय
स्थानिवद् भावेन पुनस्तत्रैव ङित्वबुद्ध्या याडपि भवति याडपि क्रियते तेन रमायाम इत्यादि शब्दाः सिद्ध्यन्ति। यदि चोच्येत कावश्यकता अत्र बाध्यबाधक भावस्य एवं विधः प्रश्नः भवितुमर्हति। तत्र समाधीयते जायतामत्र पूर्वमेव याट् पश्चात् यदागम परिभाषया याट् सहितस्य निसमुद्ध्या निबुद्ध्या तत्र निबुद्ध्या क्रियताम आम इत्यपि तत्र उच्यते यदागम परिभाषोपस्थाप्यस्य निर्दिश्यमानता नैव भवति अन्यथा अपिवत् इति प्रयोगे अडागम सहितस्य पाबुद्ध्यापिवादेशे कृते अपिवत् इति रूपमेव न संपत्स्यते। तादृश रूपस्यैव अनापत्तिः स्यात्। द्वितीयश्च अयमपि दोषः शक्यते वक्तुं यत् यदि याट् सहितस्य ङि प्रत्ययस्य आमादेशः विधीयते तदा रमायाम इत्यत्र यकार श्रवणानापत्तिः स्यात्। यकारः एव न श्रूयेत। तस्मात् अत्र पक्षे अपवादशास्त्रस्य पूर्वं प्रवृत्तिः एतत् कर्तृकं बाध्यशास्त्रस्य बाधनं भवति। बाधकशास्त्रस्य प्रवृत्तेः अनन्तरं यदि उत्सर्गशास्त्रस्य प्राप्तिर्न भवति तदा पश्चादपि तदीया प्रवृत्तिः न भवति नैव क्रियते। यथा पचेयुः इति लिङ्गः प्रयोगे पच यास उस् इति स्थिते किं भवति तत्र प्राप्तस्य अतो दीर्घो यञि इति इत्यस्य बाधके निरवकाशे यादेशे कृते यादित्वाभावात् तत्र दीर्घस्य प्राप्तिरेव नास्ति। अतो हेतोः पश्चात् दीर्घो न भवति। इदमत्र बोध्यम् अस्माभिः यत् यथा द्वितीय बाधबीजे अपवादशास्त्रेण उत्सर्गशास्त्रोद्देश्यतावच्छेदके स्वप्रवृत्तियोग्यातिरिक्तत्वेन संकोचः स्वविधेय कार्यासक्तातिरिक्तत्वेन वा संकोचः क्रियते येन सर्वेषाम् इत्यत्र सुटः पूर्वं नुट् न भवति कृते च सुटि पुनरपि नुट् पश्चादपि न भवति। तृतीय बाध बीजम् एतादृशं नास्ति। तस्य स्वरूपं भिन्नं। तत्र किं स्वरूपम् इति जिज्ञासायाम् उच्यते। अनेन तु एवं क्रियते उत्सर्गशास्त्रोद्देश्यतावच्छेदकावच्छिन्ने स्वप्रवृत्ति योग्यातिरिक्तत्वेन संकोचः क्रियते न तु स्वप्रवृत्ति घटितातिरिक्तत्वेन संकोचः क्रियते। तेन रमायामित्यत्र जातेपि आम तत्र पश्चादपि याट् भवति। स्वस्य पूर्वं प्रवृत्तिरेव अपवादकर्तृकम् उत्सर्ग कर्मकं बाधनं भवति। अपवादः उत्सर्गं बाधते। चतुर्थबाधबीजस्य इदम् उदाहरणं शक्यते वक्तुं यत् यथा कुलमिति प्रयोगः विद्यते। कुल सु इत्यवस्थायाम् अतोमिति सूत्रं प्रवर्तते। सोरमादेशः प्राप्तः। तत्र समूर्नपुंसकात् इत्यनेन सोर्लुगपि प्राप्तः। अम्भावः लुकः अप्राप्तौ अचरितार्थः वर्तते। पुनः यदि कृते अमि तस्य लुक् भवति तदा अतोमिति सूत्रस्य प्रणयनम् एव रचनमेव व्यर्थं भवति। अतोऽत्र द्वितीयबाधबीजवत् स्वविहित कार्याश्रयत्वेन स्वविहित कार्याश्रयातिरिक्तत्वेन संकोचः क्रियते। तेन अमुत्तरं तस्य लुक् न भवति। अत्र च भवति बाधनं प्रथमेनापि बाधबीजेन। तेन उत्सर्गस्य समूर्नपुंसकादिति सूत्रस्य अपवादशास्त्रतः पूर्वं प्रवृत्तिरेव न भवति। इदमपि अत्र बोद्धुं शक्यते यत् यत्र द्वितीयबाधबीजेन भवति बाध्यबाधकभावः तत्र सत्यपि संभवे बाधनं भवति। अपवादशास्त्रं यदि उत्सर्गशास्त्र पूर्वप्रवृत्त्यनन्तरं चरितार्थं भवितुं शक्नोति तथापि तदीयो बाधः क्रियते एव। अयं च बाध्यबाधकभावः तत्र कौण्डिन्य न्यायात् भवति। अर्थात् अत्र उत्सर्गशास्त्रं न पूर्वं प्रवर्तते न च पश्चात् प्रवर्तते इति भावः।
वस्तुतः अत्र भूति टीकायां मूले यद् वाक्यं लिखितं वार्तिकमतन्तु भाष्यकृता दूषितत्वात् लक्ष्यसिद्ध्यर्थं लक्ष्यसिद्ध्युपयोगी नास्ति, अतः वार्तिकमतम् अनादरणीयं। तत्र कारणं भूतिकारेण निक्षिप्तं यथोत्तरं मुनीनां प्रामाण्यात्। अत्रैव पुनः तत्र कौन्यन्यायोऽपि तदप्राप्तियोग्ये अचरितार्थविषयः विधेयविषयः एव इति तदितश्वतामादेः धातोरेकादोहलादे क्रियासंयोग विहारे यङ् इत्यादिषु सूत्रेषु भाष्ये स्पष्टं। तो भाष्येषु स्पष्टम् इति प्रतीकमुपादाय भूतिकारेण भूयान् विचारः बहुविचारः कृतः। भाष्ये स्पष्टम् इत्यत्र अनवकाशत्वविषयत्वं तृतीयस्वतामादे इति विधेयविषयत्वं तु धातोरेकाचः इति सूत्रस्य अस्य न्यायस्य प्रतिपादितम् इत्यर्थः इत्यादीनि वाक्यानि तत्र उक्तानि। अन्ते भूत्याम् एकं वाक्यम् उपात्तं, तच्च सिद्धान्तभूतं वाक्यं। यदि अनुवादेपि एतन्याय संचारः नाम तक्रकौण्डिन्यन्यायस्य संचारः स्यात् तदा न्यायेनैव धातोरेकाचः इत्यस्य बाधसिद्धिः स्यात्। पुनः विशेषासंप्रत्यात् इति यद् वाक्यम् उच्चारितं तत्र अनुकर्षणार्थः यच्चकारः उपात्तः तस्य उपादानस्य वैयर्थ्यं भवति इति भावः इति वाक्यम् उक्त्वा भूतिकारेण अस्य सिद्धान्तस्य उल्लेखः कृतः। इदानीं तस्य परिष्कारः क्रियते, तस्य विचारः क्रियते यत् गत्यर्थेभ्यः धातुभ्यः भृशं गत्वा भृशं गन्ता इत्यर्थे जङ्गमः इत्यादि प्रयोगः भवति। तादृशप्रयोगसाधनाय क्रियासंविहारे यङ् इष्यत् एव। एवं च एतेन ज्ञायते यत् तक्रकौण्डिन्यन्यायः विधेयविषयः एवेति इति नवीनमतम् अत्र उपक्षिप्तं। भूतिकारेण यन्मतं निर्दिष्टं संक्षेपेण तस्य प्रकाशः एवं शक्यते कर्तुं। किञ्च विशेषविहितेन सामान्यविहितस्य बाधः उत्सर्गापवादस्थले तत्रैवायं दृष्टान्तः मिदिचोऽन्त्यात्परः इति सूत्रे भाष्ये उक्तः यत् विशेषानुवादेन सामान्यानुवादस्य बाधे दृष्टान्तो लौकिकः नास्ति, नाप्येतद् विषये नियमेन तत्प्राप्तिरस्ति। तस्मात् चकारेण क्रियासमविहारे च इत्यत्रापि विधेयासंप्रत्यात् इति सम्बन्धात् भृशं जपति इति जञ्जप्यते। भृशं जपति जञ्जप्यते इत्याद्यर्थविशेषस्य जञ्जप्यते इति वृत्तेः ये भिन्न अर्थः भिन्नः, भृशं जपति इति वाक्येन ये गम्यमानः अर्थः भिन्नः इति यगन्तात् तादृशार्थस्य अप्रत्ययः विद्यते इति उद्योते स्वयं श्रीमता नागेशभट्टेन उक्तम्। अतः नवीनमते ग्रहणपदस्वारस्य स्थापनं चकारकरणस्य सार्थक्यं किंच जंगम इत्यादि प्रयोगस्य सिद्धिः तदैव भवति यथा भवति नव्यानां मते तथा प्राचीनानां मते न भवति। यत् उक्तं यत् अत्र यत् नित्यग्रहणं विद्यते तत्र तत् नित्यग्रहणं तक्रकौण्डिन्यन्यायस्य अनित्यत्वज्ञापनाय विद्यते इति यदि उच्येत तदानीं तेन पूजितः इत्यस्य सिद्धिः यथा पूजितो यस्सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः, पूजितो यस्सुरासुरैः सुरासुरैः पूजिता इति यत् दृश्यते एवं भूतः प्रयोगः दृश्यते तदपि साधु संपद्यते इत्यपि वक्तुं न शक्यते। यतोहि भूतकालवर्तमानकालप्रत्ययोः एकस्मिन् काले प्राप्त्यभावः प्राप्तिर्नास्ति, अतः तक्रकौण्डिन्यन्यायस्य स विषयः एव नास्ति, अतः नवीनमतमेव ज्यायः इति संक्षेपेण तत्र भूतिटीकायाम् उक्तं विद्यते। अतः परं मया किञ्चित् उक्त्वा विरंस्यते। अत्र तृतीयबाधबीजेन बाध्यबाधकभावो तत्र भवति, बाध्यबाधकभावस्तत्र भवति।
केवलम् अनवकाशत्वेनैव अयं च बाध्यबाधकभावः स्वस्य पूर्वं प्रवृत्तिरूपः विद्यते, उत्सर्गस्य पूर्वम् अप्रवृत्तिरूपो वा बोध्यः। अतएव रमायाम् इत्यत्र पूर्वं जाते अपवादशास्त्रीये कार्ये आमी, तत्रैव आमी स्थानिवद्भावेन नित्वबुद्ध्या प्रवृत्तेन याडापः इति सूत्रेण विधीयते याट् इत्यपि। अतः रमायाम् इति रूपं निष्पद्यते। इदानीम् अत्र बाध्यबाधकभावविषये वार्तिककार मतं भाष्यकार मतं च नितान्तं विरुद्धं विद्यते, तयोः वैभिन्यम् उपलभ्यते। वार्तिककारः कथयति यत् असम्भवे एव बाधकत्वं, किंच बाधकत्वस्य बीजं भवति विरोधः, स च असम्भवे एव सम्भवति इति तत्रैव बाध्यबाधकभावः भवति। यथा वृद्धिरेचि इत्यस्य उदाहरणे यदि प्रवर्तेत, वृद्धिरेचि इत्यस्य उदाहरणे यदि आद्गुणः इति सूत्रं प्रवर्तेत, तदा वृद्धिरेचि इति सूत्रं सर्वथा अनवकाशमेव स्यात् इति भवति वृद्ध्या गुणस्य बाधः। वृद्धेः अनवकाशत्वमेव तस्य बाधकत्वप्रयोजकं भवति। परन्तु भाष्यकार मतानुसारं सत्यपि संभवे बाधनं भवति। यदि असंभवे एव बाधकत्वं स्वीकरिष्यते तदा ऊर्नुनाव इत्यत्र कथमपि नास्ति असंभवः। प्रथमे काचो द्वित्वस्य विषयः भिन्नः, द्वितीये काचो द्वित्वस्य विषयः भिन्नः, अतः जायतामत्र पृथक् पृथक् उभयोः द्वित्वम्। नास्ति अत्र असंभवः अनवकाशत्वं विरोधत्वं च। तावतापि द्वितीये काचो द्वित्वेन प्रथमे काचो द्वित्वं बाध्यते एव। विषयभेदेपि सत्यपि संभवे बाधनं भवत्येव। अन्यथा ऊर्नुनाव इत्यत्र द्वयोरपि द्वित्वयोः संभवेन कृते द्वित्वे उभयत्र अनिष्टं रूपम् आपद्येत। एवं उपर्युक्त प्रपंचेन कथा विस्तारेण अपवादस्य बाधकत्वं व्यक्तं भवति। किन्तु भवन्ति कानिचित् स्थलानि तादृशानि यदा अपवादशास्त्रस्य बाध्यद्वयं भवति। अपवादशास्त्रेण किं शास्त्रं बाध्यं किंच न बाध्यम् इति विचारोपि महत्त्वं बिभर्ति। अस्यां विचारणायाम् अस्माकं समक्षं परिभाषाद्वयम् उपतिष्ठते। सा च परिभाषा पुरस्तात् अपवादाः अनन्तरान् विधिं बाधन्ते नोत्तरानिति पुरस्तात् अपवाद संबंधिनी परिभाषा, अपरा च परिभाषा मध्येपवाद संबंधिनी परिभाषा भवति च। एवं स्थितिः यदा अपवादशास्त्रं पूर्वं भवति, बाध्यशास्त्रद्वयं च उत्तरं भवति, अपरत्र अपवादशास्त्रं मध्ये तिष्ठति, तद्बाध्यं शास्त्रद्वयं च उभयतः भवति। तत्र यदा अपवादशास्त्रं पूर्वं भवति तदा प्रवर्तते पुरस्तादपवादन्यायः। अनेन न्यायेन अपवादशास्त्रद्वारा बाध्यशास्त्रयोर्मध्ये यः विधिः अनन्तरो भवति स एव बाध्यते। यथा एते धत्यूट्सु इत्यस्य उदाहरणे क्वचित् उपैति इत्यादौ एङि पररूपम् इत्यनेन पररूपं प्राप्नोति, क्वचित् च शिवेः इत्यत्र ओमाङ्गोश्च इत्यनेन पररूपं प्राप्नोति। अत्र च विधायकं शास्त्रं वृद्धिविधायकं शास्त्रं विद्यते। एते धत्यूट्सु इति शास्त्रं विद्यते। एतस्मात् अनन्तरः साक्षात् परवर्ती विधिर्भवति एङि पररूपम् इति। अतः पररूपविधिः अयमेव विधिर्बाध्यते, तेन उपैति इत्यत्र वृद्धिः जायते। अत्र चरितार्थं बाधकशास्त्रं शिवेः इति प्रयोगे परत्वात् तदेव शास्त्रं बाध्यते। तेन शिवेः इत्यत्र पररूपम् एव भवति, तत्र वृद्धिर्न जायते। यत्र च अपवादशास्त्रं मध्ये तिष्ठति तत्र मध्येपवादन्यायेन पूर्वस्य विधेर्बाधो भवति, न तु उत्तरस्य। इदम् अत्र अवधेयं यत् अपवादशास्त्रे पक्षद्वयं विद्यते। तच्च पक्षद्वयं बाध्यसामान्यचिन्तापक्षः बाध्यविशेषचिन्तापक्षः इति। अनयोर्मूलं किं विद्यते? यद्यपि शेखरे मूले इदमेव मूलं लिखितं विद्यते। येन न प्राप्ति न्याये यदा येन पदेन स्वस्य ग्रहणं भवति तदा बाध्यसामान्यचिन्तापक्षः भवति।
अत्र पक्षे यत् यत् प्राप्तं भवति तत् तत् सर्वं बाध्यं भवति। यदा च येन पदेन शास्त्रस्य कार्यस्य वा ग्रहणं भवति तदा विशेष बाध्य विशेष चिंता पक्षः उदेति। अस्मिन् पक्षे इदं न्यायद्वयं प्रवर्तते। तत्र बाध्य सामान्य पक्षस्य उदाहरणं भवति अकस्सवर्ण इति सूत्रेण इको यणचि आद्गुणः इत्यनयोर् बाधः क्रियते। एतादृशम् अपवादशास्त्रं क्वचित् चरितार्थं भवति चेत् तदा अंतरंगशास्त्रेण तत् बाध्यते। यथा यणगुणयोः अपवादः अकस्सवर्ण दीर्घ इति शास्त्रम्। दैत्यारिः इति प्रयोगे गुणेन साकं समानाश्रये उदाहरणे दीर्घं विधाय तत् शास्त्रं चरितार्थं विद्यते। परन्तु अयजे इन्द्रम् अयज इ इन्द्रम् इत्यस्थितौ प्रयोगे अंतर्भूत निमित्तेन अंतरंगेन गुणेन बाध्यते एव। अतो भिन्नमपि स्थलं भवति क्वचित् यत्र अपवादशास्त्रं परशास्त्रेण बाध्यते। यथा भवतात् इति प्रयोगे अपवादोपि नित्य इति सूत्रम् अनन्यार्थ नित्सु अनन्यार्थ नित्वेषु अनगादिषु चरितार्थं गुणवृद्धि निषेध प्रयोजनके तातंगी परेण अनेकाल्सित सर्वस्य इति सूत्रेण सर्वादेशेन बाध्यते। एवं रीत्या अपवादस्य यस्य सर्वतोऽधिकं बलवत्वं विद्यते तदपि शास्त्रं तदपि अपवादशास्त्रं यत्र तत्र अंतरंगैः परैः शास्त्रैर्बाध्यत एव। इतेन किम् आयातं यत् अपवादशास्त्रं बलवत्तमं विद्यते तत् साधु अथापि तदपि यत्र तत्र अंतरंगत्वात् परत्वात् च तदपि बाध्यते। पूर्वं बहिरंग बाधकत्वं प्रत्यपादि अंतरंगस्य अंतरंगशास्त्रं बहिरंग बाधकं सिद्धं तस्य अंतरंगस्य स्वरूपं स्थल विशेषानुरोधात् परिवर्तते। यथा क्वचित् धातुपसर्गयोः कार्यमंतरंगं बहिरंगेन लुका बाध्यते एव तथा चोक्तम् अंतरंगानपि विधीन् बहिरंगो लुक् बाधते। यथा गोमत्प्रियः इत्यत्र गोमत्सु प्रियसु गोमान् प्रियः यस्य इत्यवस्थायां पूर्वोपस्थितिकत्वात् अंतरंगोपि हलङ्ग्यादि रूपः समासानन्तरं प्रातिपदिक संज्ञा प्रयोज्य बहिरंग लुका तत्शास्त्र स च हलङ्ग्यादि रूपः बाध्यते। अतएव गोमत्प्रियः इत्यत्र नुम् न दृश्यते नुमो भावः विद्यते। लुको बलवत्वे बीजं भवति प्रत्यय लक्षण प्रतिबंधकत्वमेव। अतः इतोऽधिकं किं मया वक्तव्यं भूयान् विचारः कृतः। पूर्वं तु मम तथा वैकृत्यं बुद्धौ अजायत इदानीं किञ्चित् स्वास्थ्यम् अवाप्तम्। अतः अवसाने स्वकीयां परमाराध्यां भगवतीं श्री जगज्जननीं जानकीं नामं तत्प्राणाधारं भगवन्तं श्रीरामचन्द्रं कोदण्डपाणिं जनकजाजानीं च नामं भवादृशान् विदुषः प्रणम्य विशिष्य ये गुरुचरणाः श्री आचार्य श्री राम मनोहर मिश्र आख्याः तेषां दर्शनं मया अलम्भि बहुवारं। चरमकाले अवसानकाले अपि तेषां दर्शनं मया व्यधायि। तान् गुरुवरान् प्रणम्य अयं यः वाग्विधि इयं या वाक्सपर्या अभूत् सा च अखिलापि वाक्सपर्या तस्यै उपकल्पिता भवतु। तेषां प्रीतये जायतां तेषां प्रीतये कल्पताम् इति उक्त्वा मह्यम् अवसरं दत्तवते आचार्यप्रवराय रमाकान्तपाण्डेयाय स्वकीयं कार्तव्यं विनिवेदयामि। नमस्कारः। मैं इसको बंद कैसे करूं? यह भी एक महाविपत्ति उपस्थित है। ये कैसे करूं? ये कांड तो हो गया, अब कांड का अवसान कैसे हो? लो, अब ये भी एक महती विपत्ति आ गई।
अब छोड़ देता हूँ, अब कोई चिंता नहीं है। अब ऐसे भी रहे तो अब जिनका टेंशन है वो जानेंगे।